नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्माध्यायात् समुद्धृतः एकोनविंशतितम श्लोकः एव अहमत्र पठामि। तस्मादासक्तः सततं कार्यं कर्म समाचर, असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः। अथ श्लोकस्य पदच्छेदः। तस्माद् असक्तः सततं कार्यं कर्म समाचर, असक्तः हि आचरन् कर्म परम् आप्नोति पूरुषः। अनन्तरं श्लोकस्य अस्य अन्वयः। तस्माद् असक्तः कार्यं कर्म सततं समाचर, असक्तकर्म आचरन् पूरुषः परम् आप्नोति। अनन्तरं श्लोकस्य अस्य सारांशश्च। अर्जुनः कृष्णं प्रति इत्थं वदति। अतः हे अर्जुन, त्वं कर्मफलं विना कर्तव्यकर्म आचर, यतः निष्कामप्रवर्तनं भक्तं परमं मोक्षपदं प्राप्तुं सहायकरं भवति। धन्यवादः।